द्वादशः सर्गः। हनूमद्विषादः। स तस्य मध्ये भवनस्य मारुतिः लतागृहांश्चित्रगृहान्निशागृहान् जगामसीतां प्रतिदर्शनोत्सुको न चैव तां पश्यति चारुदर्शनां। स चिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य तां। ध्रुवन्न सीता ध्रियत यथा न मे विचिन्वतो दर्शनमेति मैथिली। सा राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षणतत्परा सती। अनेन नूनं प्रतिधुष्टकर्मणा हता भवेदार्यपथे वरे स्थिता। विरूपरूपा विकटा विवच्चसो महानना दीर्घविरूपदर्शनाः। समीक्ष्य सा राक्षसराजयोषितो भयाद्विनष्टा जनकेश्वरात्मजा। सीतामदृष्ट्वा ह्यनवाप्य पौरुषं यहृत्यकालं सह वानरैश्चिरम्। न मेऽस्ति सुग्रीव समीपगागतिः सुतीक्ष्णदण्डो बलवांश्च वानरः। दृष्टमन्तः पुरं सर्वं दृष्ट्वा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः। किन्नु मां वानराः सर्वे गतं वक्षन्ति सङ्गताः। गत्वा तत्र त्वया वीरा किं कृतं तद्वदस्व नः। अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां। ध्रुवं प्रायमुपैष्यन्ति कालस्य व्यतिवर्तने किं वा वक्षति वृद्धश्च जाम्बवानङ्गदश्च सः। कथं पारं समुद्रस्य वानराश्च समागताः। अनिर्वेदश्रियो मूलमनिर्वेदः परं सुखम्। अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः। करोति सफलं जन्तोः कर्म यत्तत् करोति सः। तस्मादनिर्वेदकरं यत्नं चेष्टेऽहमुत्तमम्। भूयस्तावद्विचयिष्यामि न यत्र विचयः कृतः। अदृष्टांश्च विचयिष्यामि देशान् रावणपालितान्। आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूयः क्रीडागृहाणि च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः। इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे भूमिगृहान् चैत्यगृहान् गृहाति गृहकानपि उत्पतन् निष्पतंश्चापि तिष्ठन् गच्छन् पुनः पुनः। आपावृण्वंश्च द्वाराणि कपाटान्यवघाटयन् प्रविशन् निष्पतंश्चापि प्रपतन् उत्पतन्नपि सर्वमप्यवकाशञ्च व्यचचार महाकपिः। चतुरङ्गलमात्रोऽपि नावकाशः स विद्यते। रावणान्तःपुरे तस्मिन् यं कपिर्न जगामसः। प्राकारान्तररथ्याश्च वेदिकाश्चैत्यसंशयाः दीर्घिकाः पुष्करिण्यश्च सर्वं तेनावलोकितम्। राक्षस्यो विविधाकारा विरूपा विकटास्तदा दृष्टा हनुमता तत्र न तु सा जनकात्मजा। रूपेण प्रतिमालोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु राघवनन्दिनी। नागकन्यावरारोहा पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र न तु सीता सुमध्यमा। प्रमथ्य राक्षसेन्द्रेण नागकन्या बलाद्धृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी। सोपश्यंस्ता महाबाहुः पश्यंश्चान्यावरस्त्रियः विषसादमुहुर्धीमान् हनुमान् मारुतात्मजः। उद्योगं मानरेन्द्राणां प्लवनं सागरस्य च व्यर्थं वीक्ष्य निरसुतश्चिन्तां पुनरुपागमत्। अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपजगामाथ शोकोपहतचेतनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनूमद्विषादो नाम द्वादशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।